श्री गणेशाय नमः। अथ श्री सूर्यस्तुतिः। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अंचतीत्यात्मनो लक्ष्यम्य यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्यात् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्त्यदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्युर्नामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमेति स्वरन्नेति स सूर्यम् इति कथ्यते स्वरूपं यो दिशत्वेवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जु सर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। तथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयो गतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्यग्नो नीलत्वं तथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीस्तनुः इत्यादीनां धर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विष्णवे हेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यं मादित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणने च नमो नमः। हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो ध्रुमणे निशम् चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्ततोर्ध्वतः वामतः सभ्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः
आवयोरन्तरं नास्ति चावां सच्चित् सुखात्मकौ। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते। सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः। जगदात्मतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अंचतीत्यात्मनो लक्ष्यम्य यस्मिन् स्पष्टं विभासते। स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूयते नेन विश्वं यत् सविता तेन कथ्यते। सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्यात् भवन्ति भूतानि सूर्येण पालितानि तु। यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्त्यदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः। एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्युर्नामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमेति स्वरन्नेति स सूर्यम् इति कथ्यते। स्वरूपं योऽदिशत्वेवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जु सर्पश्च रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। तथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्यग्नो नीलत्वं तथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीस्तनुः इत्यादीनामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विष्णवे हेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यं मादित्याय नमो नमः। दिवाकराय चारकाय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे। सहस्ररश्मये तुभ्यं घृणने च नमो नमः। हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे। मार्तण्डाय नमस्तुभ्यं नमो ध्रुमणे निशम्। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतो धस्ततोर्ध्वतः वामतः सभ्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः। आवयोरन्तरं नास्ति चावां सच्चित् सुखात्मकौ।
प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्यम्य यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्यात् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्त्यदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्नामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्यम् इति कथ्यते स्वरूपं योदिशत्वेवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जु सर्पस्य रज्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् तथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम् यथैव व्यग्नो नीलत्वं तथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीस्तनुः इत्यादीनां धरतायस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विष्णवे हेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं मादित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो ध्रुमणे निशम् चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्ततोर्ध्वतः वामतः सभ्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित् सुखात्मकौ प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते
सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्यम्य यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्यात् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्त्यदारात्रौ चन्द्रे तारागणेषु च निखिलां भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्नामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्यम् इति कथ्यते स्वरूपं यो दिशत्वेवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जु सर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् तथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम् यथैव व्यग्नो नीलत्वं तथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीस्तनुः इत्यादीनां धर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विष्णवे हेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं मादित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो ध्रुमणे निशम् चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्ततोर्ध्वतः वामतः सभ्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित् सुखात्मकौ प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्
सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मतीति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्यम्य यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्यात् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्त्यदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्नामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्यम् इति कथ्यते स्वरूपं योदिशत्वेवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जु सर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् तथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम् यथैव व्यग्नो नीलत्वं तथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीस्तनुः इत्यादीनां धर्तायस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विष्णवे हेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं मादित्याय नमो नमः दिवाकराय चारकाय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो ध्रुमणे निशम् चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्ततोर्ध्वतः वामतः सभ्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित् सुखात्मकौ प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः
जगदात्मतीति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्यम्य यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्यात् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्त्यदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्नामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्यम् इति कथ्यते स्वरूपं योदिशत्वेवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जु सर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् तथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम् यथैव व्यग्नो नीलत्वं तथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीस्तनुः इत्यादीनां धर्तायस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विष्णवे हेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं मादित्याय नमो नमः दिवाकराय चारकाय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो ध्रुमणे निशम् चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्ततोर्ध्वतः वामतः सभ्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित् सुखात्मकौ प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्
अञ्चतीत्यात्मनो लक्ष्यम्य यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्यात् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभा शान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलां भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्नामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्यम् इति कथ्यते स्वरूपं योदिशत्वेवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जु सर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् तथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम् यथैव व्यग्नो नीलत्वं तथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीस्तनुः इत्यादीनां धरतायस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विष्णवे हेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं मादित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो ध्रुमणे निशम् चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्ततोर्ध्वतः वामतः सभ्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित् सुखात्मकौ प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अञ्चतीत्यात्मनो लक्ष्यम्य यस्मिन् स्पष्टं विभासते
स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्यात् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्त्यदारात्रौ चन्द्रे तारागणेषु च निखिलां भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्नामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्यम् इति कथ्यते स्वरूपं यो दिशत्वेवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जु सर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् तथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम् यथैव व्यग्नो नीलत्वं तथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीस्तनुः इत्यादीनामधरतायस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विष्णवे हेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं मादित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो ध्रुमणे निशम् चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्ततोर्ध्वतः वामतः सभ्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित् सुखात्मकौ प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्यम्य यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्
बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्यात् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्त्यदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्नामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्यम् इति कथ्यते स्वरूपं योदिशत्वेवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जु सर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् तथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम् यथैव व्यग्नो नीलत्वं तथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीस्तनुः इत्यादीनामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विष्णवे हेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं मादित्याय नमो नमः दिवाकराय चारकाय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो ध्रुमणे निशम् चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्ततोर्ध्वतः वामतः सभ्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित् सुखात्मकौ